उपेन्द्रो वामनो प्रांशु अमोघ शुचिरुचितः अतीन्द्रः संग्रहः सर्गो धृतात्मा नियमो यमः। उपेन्द्रो वामनो प्रांशु अमोघ शुचिरुचितः अतीन्द्रः संग्रहः सर्गो धृतात्मा नियमो यमः। उपेन्द्रो वामनो प्रांशु अमोघ शुचिरुचितः अतीन्द्रः संग्रहः सर्गो धृतात्मा नियमो यमः। उपेन्द्रो वामनो प्रांशु अमोघ शुचिरुचितः अतीन्द्रः संग्रहः सर्गो धृतात्मा नियमो यमः। उपेन्द्रो वामनो प्रांशु अमोघ शुचिरुचितः अतीन्द्रः संग्रहः सर्गो धृतात्मा नियमो यमः। उपेन्द्रो वामनो प्रांशु अमोघ शुचिरुचितः अतीन्द्रः संग्रहः सर्गो धृतात्मा नियमो यमः। उपेन्द्रो वामनो प्रांशु अमोघ शुचिरुचितः अतीन्द्रः संग्रहः सर्गो धृतात्मा नियमो यमः। उपेन्द्रो वामनो प्रांशु अमोघ शुचिरुचितः अतीन्द्रः संग्रहः सर्गो धृतात्मा नियमो यमः। उपेन्द्रो वामनो प्रांशु अमोघ शुचिरुचितः अतीन्द्रः संग्रहः सर्गो धृतात्मा नियमो यमः। उपेन्द्रो वामनो प्रांशु अमोघ शुचिरुचितः अतीन्द्रः संग्रहः सर्गो धृतात्मा नियमो यमः। उपेन्द्रो वामनो प्रांशु अमोघ शुचिरुचितः अतीन्द्रः संग्रहः सर्गो धृतात्मा नियमो यमः। उपेन्द्रो वामनो प्रांशु अमोघ शुचिरुचितः अतीन्द्रः संग्रहः सर्गो धृतात्मा नियमो यमः। उपेन्द्रो वामनो प्रांशु अमोघ शुचिरुचितः अतीन्द्रः संग्रहः सर्गो धृतात्मा नियमो यमः। उपेन्द्रो वामनो प्रांशु अमोघ शुचिरुचितः अतीन्द्रः संग्रहः सर्गो धृतात्मा नियमो यमः। उपेन्द्रो वामनो प्रांशु अमोघ शुचिरुचितः अतीन्द्रः संग्रहः सर्गो धृतात्मा नियमो यमः। उपेन्द्रो वामनो प्रांशु अमोघ शुचिरुचितः अतीन्द्रः संग्रहः सर्गो धृतात्मा नियमो यमः। उपेन्द्रो वामनो प्रांशु अमोघ शुचिरुचितः अतीन्द्रः संग्रहः सर्गो धृतात्मा नियमो यमः। उपेन्द्रो वामनो प्रांशु अमोघ शुचिरुचितः अतीन्द्रः संग्रहः सर्गो धृतात्मा नियमो यमः। उपेन्द्रो वामनो प्रांशु अमोघ शुचिरुचितः अतीन्द्रः संग्रहः सर्गो धृतात्मा नियमो यमः। उपेन्द्रो वामनो प्रांशु अमोघ शुचिरुचितः अतीन्द्रः संग्रहः सर्गो धृतात्मा नियमो यमः। उपेन्द्रो वामनो प्रांशु अमोघ शुचिरुचितः अतीन्द्रः संग्रहः सर्गो धृतात्मा नियमो यमः। उपेन्द्रो वामनो प्रांशु अमोघ शुचिरुचितः अतीन्द्रः संग्रहः सर्गो धृतात्मा नियमो यमः। उपेन्द्रो वामनो प्रांशु अमोघ शुचिरुचितः अतीन्द्रः संग्रहः सर्गो धृतात्मा नियमो यमः। उपेन्द्रो वामनो प्रांशु अमोघ शुचिरुचितः अतीन्द्रः संग्रहः सर्गो धृतात्मा नियमो यमः। उपेन्द्रो वामनो प्रांशु अमोघ शुचिरुचितः अतीन्द्रः संग्रहः सर्गो धृतात्मा नियमो यमः। उपेन्द्रो वामनो प्रांशु अमोघ शुचिरुचितः अतीन्द्रः संग्रहः सर्गो धृतात्मा नियमो यमः। उपेन्द्रो वामनो प्रांशु अमोघ शुचिरुचितः अतीन्द्रः संग्रहः सर्गो धृतात्मा नियमो यमः। उपेन्द्रो वामनो प्रांशु अमोघ शुचिरुचितः अतीन्द्रः संग्रहः सर्गो धृतात्मा नियमो यमः। उपेन्द्रो वामनो प्रांशु अमोघ शुचिरुचितः अतीन्द्रः संग्रहः सर्गो धृतात्मा नियमो यमः। उपेन्द्रो वामनो प्रांशु अमोघ शुचिरुचितः अतीन्द्रः संग्रहः सर्गो धृतात्मा नियमो यमः। उपेन्द्रो वामनो प्रांशु अमोघ शुचिरुचितः अतीन्द्रः संग्रहः सर्गो धृतात्मा नियमो यमः। उपेन्द्रो वामनो प्रांशु अमोघ शुचिरुचितः अतीन्द्रः संग्रहः सर्गो धृतात्मा नियमो यमः। उपेन्द्रो वामनो प्रांशु अमोघ शुचिरुचितः अतीन्द्रः संग्रहः सर्गो धृतात्मा नियमो यमः। उपेन्द्रो वामनो प्रांशु अमोघ शुचिरुचितः अतीन्द्रः संग्रहः सर्गो धृतात्मा नियमो यमः। उपेन्द्रो वामनो प्रांशु अमोघ शुचिरुचितः अतीन्द्रः संग्रहः सर्गो धृतात्मा नियमो यमः।
उपेन्द्रो वामनो प्रांशु अमोघ शुचिरुचितः अतीन्द्रः संग्रहः सर्गो धृतात्मा नियमो यमः। उपेन्द्रो वामनो प्रांशु अमोघ शुचिरुचितः अतीन्द्रः संग्रहः सर्गो धृतात्मा नियमो यमः। उपेन्द्रो वामनो प्रांशु अमोघ शुचिरुचितः अतीन्द्रः संग्रहः सर्गो धृतात्मा नियमो यमः। उपेन्द्रो वामनो प्रांशु अमोघ शुचिरुचितः अतीन्द्रः संग्रहः सर्गो धृतात्मा नियमो यमः। उपेन्द्रो वामनो प्रांशु अमोघ शुचिरुचितः अतीन्द्रः संग्रहः सर्गो धृतात्मा नियमो यमः। उपेन्द्रो वामनो प्रांशु अमोघ शुचिरुचितः अतीन्द्रः संग्रहः सर्गो धृतात्मा नियमो यमः। उपेन्द्रो वामनो प्रांशु अमोघ शुचिरुचितः अतीन्द्रः संग्रहः सर्गो धृतात्मा नियमो यमः। उपेन्द्रो वामनो प्रांशु अमोघ शुचिरुचितः अतीन्द्रः संग्रहः सर्गो धृतात्मा नियमो यमः। उपेन्द्रो वामनो प्रांशु अमोघ शुचिरुचितः अतीन्द्रः संग्रहः सर्गो धृतात्मा नियमो यमः। उपेन्द्रो वामनो प्रांशु अमोघ शुचिरुचितः अतीन्द्रः संग्रहः सर्गो धृतात्मा नियमो यमः। उपेन्द्रो वामनो प्रांशु अमोघ शुचिरुचितः अतीन्द्रः संग्रहः सर्गो धृतात्मा नियमो यमः। उपेन्द्रो वामनो प्रांशु अमोघ शुचिरुचितः अतीन्द्रः संग्रहः सर्गो धृतात्मा नियमो यमः। उपेन्द्रो वामनो प्रांशु अमोघ शुचिरुचितः अतीन्द्रः संग्रहः सर्गो धृतात्मा नियमो यमः। उपेन्द्रो वामनो प्रांशु अमोघ शुचिरुचितः अतीन्द्रः संग्रहः सर्गो धृतात्मा नियमो यमः। उपेन्द्रो वामनो प्रांशु अमोघ शुचिरुचितः अतीन्द्रः संग्रहः सर्गो धृतात्मा नियमो यमः। उपेन्द्रो वामनो प्रांशु अमोघ शुचिरुचितः अतीन्द्रः संग्रहः सर्गो धृतात्मा नियमो यमः। उपेन्द्रो वामनो प्रांशु अमोघ शुचिरुचितः अतीन्द्रः संग्रहः सर्गो धृतात्मा नियमो यमः। उपेन्द्रो वामनो प्रांशु अमोघ शुचिरुचितः अतीन्द्रः संग्रहः सर्गो धृतात्मा नियमो यमः। उपेन्द्रो वामनो प्रांशु अमोघ शुचिरुचितः अतीन्द्रः संग्रहः सर्गो धृतात्मा नियमो यमः। उपेन्द्रो वामनो प्रांशु अमोघ शुचिरुचितः अतीन्द्रः संग्रहः सर्गो धृतात्मा नियमो यमः। उपेन्द्रो वामनो प्रांशु अमोघ शुचिरुचितः अतीन्द्रः संग्रहः सर्गो धृतात्मा नियमो यमः। उपेन्द्रो वामनो प्रांशु अमोघ शुचिरुचितः अतीन्द्रः संग्रहः सर्गो धृतात्मा नियमो यमः। उपेन्द्रो वामनो प्रांशु अमोघ शुचिरुचितः अतीन्द्रः संग्रहः सर्गो धृतात्मा नियमो यमः। उपेन्द्रो वामनो प्रांशु अमोघ शुचिरुचितः अतीन्द्रः संग्रहः सर्गो धृतात्मा नियमो यमः। उपेन्द्रो वामनो प्रांशु अमोघ शुचिरुचितः अतीन्द्रः संग्रहः सर्गो धृतात्मा नियमो यमः। उपेन्द्रो वामनो प्रांशु अमोघ शुचिरुचितः अतीन्द्रः संग्रहः सर्गो धृतात्मा नियमो यमः। उपेन्द्रो वामनो प्रांशु अमोघ शुचिरुचितः अतीन्द्रः संग्रहः सर्गो धृतात्मा नियमो यमः। उपेन्द्रो वामनो प्रांशु अमोघ शुचिरुचितः अतीन्द्रः संग्रहः सर्गो धृतात्मा नियमो यमः। उपेन्द्रो वामनो प्रांशु अमोघ शुचिरुचितः अतीन्द्रः संग्रहः सर्गो धृतात्मा नियमो यमः। उपेन्द्रो वामनो प्रांशु अमोघ शुचिरुचितः अतीन्द्रः संग्रहः सर्गो धृतात्मा नियमो यमः। उपेन्द्रो वामनो प्रांशु अमोघ शुचिरुचितः अतीन्द्रः संग्रहः सर्गो धृतात्मा नियमो यमः। उपेन्द्रो वामनो प्रांशु अमोघ शुचिरुचितः अतीन्द्रः संग्रहः सर्गो धृतात्मा नियमो यमः। उपेन्द्रो वामनो प्रांशु अमोघ शुचिरुचितः अतीन्द्रः संग्रहः सर्गो धृतात्मा नियमो यमः। उपेन्द्रो वामनो प्रांशु अमोघ शुचिरुचितः अतीन्द्रः संग्रहः सर्गो धृतात्मा नियमो यमः। उपेन्द्रो वामनो प्रांशु अमोघ शुचिरुचितः अतीन्द्रः संग्रहः सर्गो धृतात्मा नियमो यमः।
उपेन्द्रो वामनो प्रांशु अमोघ शुचिरुचितः अतीन्द्रः संग्रहः सर्गो धृतात्मा नियमो यमः। उपेन्द्रो वामनो प्रांशु अमोघ शुचिरुचितः अतीन्द्रः संग्रहः सर्गो धृतात्मा नियमो यमः। उपेन्द्रो वामनो प्रांशु अमोघ शुचिरुचितः अतीन्द्रः संग्रहः सर्गो धृतात्मा नियमो यमः। उपेन्द्रो वामनो प्रांशु अमोघ शुचिरुचितः अतीन्द्रः संग्रहः सर्गो धृतात्मा नियमो यमः। उपेन्द्रो वामनो प्रांशु अमोघ शुचिरुचितः अतीन्द्रः संग्रहः सर्गो धृतात्मा नियमो यमः। उपेन्द्रो वामनो प्रांशु अमोघ शुचिरुचितः अतीन्द्रः संग्रहः सर्गो धृतात्मा नियमो यमः। उपेन्द्रो वामनो प्रांशु अमोघ शुचिरुचितः अतीन्द्रः संग्रहः सर्गो धृतात्मा नियमो यमः। उपेन्द्रो वामनो प्रांशु अमोघ शुचिरुचितः अतीन्द्रः संग्रहः सर्गो धृतात्मा नियमो यमः। उपेन्द्रो वामनो प्रांशु अमोघ शुचिरुचितः अतीन्द्रः संग्रहः सर्गो धृतात्मा नियमो यमः। उपेन्द्रो वामनो प्रांशु अमोघ शुचिरुचितः अतीन्द्रः संग्रहः सर्गो धृतात्मा नियमो यमः। उपेन्द्रो वामनो प्रांशु अमोघ शुचिरुचितः अतीन्द्रः संग्रहः सर्गो धृतात्मा नियमो यमः। उपेन्द्रो वामनो प्रांशु अमोघ शुचिरुचितः अतीन्द्रः संग्रहः सर्गो धृतात्मा नियमो यमः। उपेन्द्रो वामनो प्रांशु अमोघ शुचिरुचितः अतीन्द्रः संग्रहः सर्गो धृतात्मा नियमो यमः। उपेन्द्रो वामनो प्रांशु अमोघ शुचिरुचितः अतीन्द्रः संग्रहः सर्गो धृतात्मा नियमो यमः। उपेन्द्रो वामनो प्रांशु अमोघ शुचिरुचितः अतीन्द्रः संग्रहः सर्गो धृतात्मा नियमो यमः। उपेन्द्रो वामनो प्रांशु अमोघ शुचिरुचितः अतीन्द्रः संग्रहः सर्गो धृतात्मा नियमो यमः। उपेन्द्रो वामनो प्रांशु अमोघ शुचिरुचितः अतीन्द्रः संग्रहः सर्गो धृतात्मा नियमो यमः। उपेन्द्रो वामनो प्रांशु अमोघ शुचिरुचितः अतीन्द्रः संग्रहः सर्गो धृतात्मा नियमो यमः। उपेन्द्रो वामनो प्रांशु अमोघ शुचिरुचितः अतीन्द्रः संग्रहः सर्गो धृतात्मा नियमो यमः। उपेन्द्रो वामनो प्रांशु अमोघ शुचिरुचितः अतीन्द्रः संग्रहः सर्गो धृतात्मा नियमो यमः। उपेन्द्रो वामनो प्रांशु अमोघ शुचिरुचितः अतीन्द्रः संग्रहः सर्गो धृतात्मा नियमो यमः। उपेन्द्रो वामनो प्रांशु अमोघ शुचिरुचितः अतीन्द्रः संग्रहः सर्गो धृतात्मा नियमो यमः। उपेन्द्रो वामनो प्रांशु अमोघ शुचिरुचितः अतीन्द्रः संग्रहः सर्गो धृतात्मा नियमो यमः। उपेन्द्रो वामनो प्रांशु अमोघ शुचिरुचितः अतीन्द्रः संग्रहः सर्गो धृतात्मा नियमो यमः। उपेन्द्रो वामनो प्रांशु अमोघ शुचिरुचितः अतीन्द्रः संग्रहः सर्गो धृतात्मा नियमो यमः। उपेन्द्रो वामनो प्रांशु अमोघ शुचिरुचितः अतीन्द्रः संग्रहः सर्गो धृतात्मा नियमो यमः। उपेन्द्रो वामनो प्रांशु अमोघ शुचिरुचितः अतीन्द्रः संग्रहः सर्गो धृतात्मा नियमो यमः। उपेन्द्रो वामनो प्रांशु अमोघ शुचिरुचितः अतीन्द्रः संग्रहः सर्गो धृतात्मा नियमो यमः। उपेन्द्रो वामनो प्रांशु अमोघ शुचिरुचितः अतीन्द्रः संग्रहः सर्गो धृतात्मा नियमो यमः। उपेन्द्रो वामनो प्रांशु अमोघ शुचिरुचितः अतीन्द्रः संग्रहः सर्गो धृतात्मा नियमो यमः। उपेन्द्रो वामनो प्रांशु अमोघ शुचिरुचितः अतीन्द्रः संग्रहः सर्गो धृतात्मा नियमो यमः। उपेन्द्रो वामनो प्रांशु अमोघ शुचिरुचितः अतीन्द्रः संग्रहः सर्गो धृतात्मा नियमो यमः। उपेन्द्रो वामनो प्रांशु अमोघ शुचिरुचितः अतीन्द्रः संग्रहः सर्गो धृतात्मा नियमो यमः। उपेन्द्रो वामनो प्रांशु अमोघ शुचिरुचितः अतीन्द्रः संग्रहः सर्गो धृतात्मा नियमो यमः। उपेन्द्रो वामनो प्रांशु अमोघ शुचिरुचितः अतीन्द्रः संग्रहः सर्गो धृतात्मा नियमो यमः।
उपेन्द्रो वामनो प्रांशु अमोघ शुचिरुचितः अतीन्द्रः संग्रहः सर्गो धृतात्मा नियमो यमः। उपेन्द्रो वामनो प्रांशु अमोघ शुचिरुचितः अतीन्द्रः संग्रहः सर्गो धृतात्मा नियमो यमः। उपेन्द्रो वामनो प्रांशु अमोघ शुचिरुचितः अतीन्द्रः संग्रहः सर्गो धृतात्मा नियमो यमः।